श्री शांत कलश गणेशाय नमः। एतानि पुष्पाणि श्री शांत कलश गणेशाय नमः। एतानि पुष्पाणि श्री शांत कलश गणेशाय नमः। दुई भाग मुड़ी একটা इदं दुर्बादलं श्री शांत कलश गणेशाय नमः। इदं बिल्वपत्रं श्री शांत कलश गणेशाय नमः। एतानि गन्धपुष्प धूपदीप ताम्बूल तथाभाग नानाविध नैवेद्यान् श्री शान्तिकलश गणेशाय नमः। इदमाचमनीयं श्री शान्तिकलश गणेशाय नमः। राखो फुल्य कल्युरु एक पुष्पांजलि श्री शान्तिकलश गणेशाय नमः। कारो कुछ राखो मेरे बहन हम लक्ष्मी और ओकर दीदी के।